हरि ही ओम श्री गुरुभ्यो भिक्षु नमः हरि ही ओम इत्यार्शे श्रीमद् रामायने वाल्मीकि ये आदिकाव्य बालकांडे पञ्च शष्टीतमा सर्गहः अथ हाइमवतीम रामा दिशम् त्यक्त्वा महामुनिः पूर्वाम् दिशमनुप्राप्य तपस्तेपे सुदारुणम् मौनम् वर्षसहस्रस्य कृत्वा व्रतमनुत्तमम् चकार प्रतिमम् रामा। तपः परमदुष्करम् वर्षसहस्रे तु काष्ठभूतम् महामुनिम् विघ्नैर्बहुभिराधूतम् क्रोधो नान्तरमाविशत् सा कृत्वा निश्चयम् राम तप आतिष्ठताव्ययम् तस्य वर्षसहस्रस्य व्रते पूर्णे महाव्रतः भोक्तुमारब्धवानन्नम् तस्मिन् काले रघुत्तमा इन्द्रो द्विजातिर्भूत्वा तं सिद्धमन्नम् अयाचत